आत्मा सुखम अक्षयमश्नुते नहि संस्पर्शजा भोगा दुःख योनय एव ते आद्यन्तवर्थक कौन्तेय न तेषु रमते बुधः शक्नोति हैव यस्सोढुं प्राक्शरीर विमोक्षणात् कामक्रोधोद्धवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखोन्तरात्मा योऽन्तः सुखोन्तरा रामः तथान्तर्ज्योतिरेवयः स योगी ब्रह्म निर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्म निर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधा यतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्म निर्वाणं वर्तते हितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यां चक्षुश्चैवान्तरे ब्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः बुधिर्मोक्षपरायणः विगतेच्छा भयक्रोधः य सदा मुक्त एव सः भोक्तारं यज्ञ तपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति हरि ओम् माता वेरी गुड माता विजयलक्ष्मी माता वेरी नाइस थैंक यू धन्यवाद धन्यवाद अहम धन्यस्मि आई एम लकी आई एम ब्लेस्ड thank you, I saw your message also, so nice you have done. Thank you. Om Tatsat Iti Srimad Bhagavata Sur Panchasur Brahma Vidyayam Yoga Shastre Shri Krishna Jana Samvade Tata Sanyasa Yoko Nama Paksa Bhagavata Om Shri Krishna Parabrahmane Namaha Vosh Paramatmane Namaha Atha Shashto Dhyaya Dhyana Yoga Solanga Gita, Gita Atme Namaskar Hare Om, Namaskar श्री भगवान उवाच अनाशत कर्म फलम कार्यम कर्म करोति यः स सन्यासी च योगी च न निरज्ञः न चाक्रियः यं सन्यासं प्राप्तुः योगं तं विद्धि पाण्डव न च सन्यस्य संकल्पः योगी भवति गच्छन् आरुह्यो मुनेः योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमं कारणमुच्यते यदा हि नेत्र्यार्थेषु न कर्म स्वनुषज्यते सर्वसंकल्पसंन्यासी योगारूढस्तदोच्यते उत्तरेतात्मनात्मानं तात्मानमवसादये आत्मैव ह्यात्मनो बन्धुः आत्मैवरिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनाचितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् चिदात्मनः प्रशब्दास्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु कथामानापमानयोः ज्ञानविज्ञानत्रिपत्तात्मा विचितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्रमकाञ्चनः सुकृन्मित्राद्युदासीन मध्यस्थद्वेष्यपत्तुषो साधुष्वमिच पापेषु समबुद्धिर्विशिष्यते योगी युक्तीत सततम् आत्मानं रहति स्थितः एकाकीयतचित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छितं नातिनीशं शैलाजनकुशोत्तरं तत्रैकाग्रं मनं कृत्वा यतचिन्तेन्द्रियक्रियः उपविश्यासने युज्यात् योगमात्मा शुद्धये समं काय शिरोगीवं धारयन् अचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं त्वं निशाचानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनस्संयम्यमश्चित्तः युक्त आसीत् मत्परः
दुर्जनेम सदात्मानम योगिन यतमानसः शांतिं निर्वाण परमा मत संस्था मत कम संस्था परिगच्छति जाग्रतो नैव चार्जुन युक्ताहारा विहारस्य चेष्टस्य कर्मसु युक्तसप्नावबोधस्य योगी योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहसर्वकामेभ्य युक्त इत्युच्यते तदा यथा दीपो निवातस्थो नैकते सोपमास्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तम् निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन् आत्मनि तुष्यति सुखम् आत्यन्तिकं यत्तत् बुद्धिग्राह्यम् अतीन्द्रियं वेति यत्र न चैवायं स्थितश्चलति तत्पतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुनापि विचार्यते तं विद्या दुःखसंयोग वियोगं वियोगं योगसंयितं स निश्चयेन योक्तव्यो योगो निर्विघ्नचेतसा सङ्कल्प प्रभवान् कामान् त्यक्त्वा सर्वानशेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेत् ृपरमेत्या गृहीतया आत्मसंस्थं